संस्कृतं ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। हरि ओम्, नमो नमः। बालकेन्द्र शिक्षणार्थम् आगतेभ्यः सर्वेभ्यः स्वागतं सुस्वागतम्। अत्र प्रथम सत्रं स्वीकरोति वेणुगोपालः मोहनमहोदयः मिलित्वा स्वीकरोति। वेणुगोपालः संस्कृत अध्यापकः, प्रभुत्वगुरुकुल पाठशालायां कार्यं करोति, संस्कृतभारती कार्यकर्ता अस्ति। सः आदिलाबाद् विभागप्रमुखरूपेण संस्कृतभारत्याः दायित्वमपि स्वीकृतवान् कुर्वन् अस्ति। इदानीं प्रथमसत्रम्, अनन्तरं अद्य अरुणा, श्रीमती अरुणा श्रीः भगिनी अस्माकं कक्षाम् एकं सत्रं स्वीकरोति। सा श्रीमती उपद्रष्ट अरुणश्रीः भगिनी पञ्चविंशतिवर्षेभ्यः संस्कृतभारत्याः कार्यकर्त्री अस्ति, अनेकानि दशदिनशिबिराणि चालितवती एषा भगिनी, बालकेन्द्राणि अपि बहु उत्तमतया चालयति। एतस्याः गृहमेव संस्कृतगृहं, गृहे सर्वे संस्कृतं वदन्ति। आन्ध्रप्रदेशस्य संस्कृतभारत्याः बालकेन्द्रप्रमुखरूपेण दायित्वमपि स्वीकृतवती एषा, अस्माकं कृते एकं सत्रं स्वीकरोति। शिक्षकेषु विशालाक्ष्मी, विशालाक्षी भगिनी, सुमङ्गली भगिनी, स्वाती, पद्मावती भगिनी इत्यादयः अपि सत्रं स्वीकुर्वन्ति, पश्यामः। वेणुगोपाल महोदय, वेणुगोपाल महोदय, मोहन महोदय, पद्मावती महोदय, आम् भाषणं क्रियतम्। स्वाती अस्ति वा? अस्मि। एषः शिक्षकः वा? पद्मावती माता वदतु। आम्। एषः वैद्यः वा? आम्। इदानीं बालकेन्द्रशिक्षणं चलति वा? आम्। आम्, उत्तमम्। अस्तु, वयम् अद्य क्रियापदानां परिचयं पठामः। अस्तु, वेणुगोपाल महोदय अस्ति वा? अस्तु। गच्छति, अस्ति वा? वेणुगोपाल महोदय अस्ति वा? आमाम्, आमाम् आम्। अस्तु, श्रूयते महोदय? अस्तु, आम्। किञ्चित् उच्चैः। मोहन् महोदयः मेसेज् पश्य, अस्तु, एतस्य द्वारा वदतु, चिन्ता नास्ति।
आम महोदय आम आम गच्छति आगच्छति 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 गच्छति आगच्छति गच्छति आम पठति पठति लिखति खादति खादति तत्र पिबति क्रीडति उत्तिष्ठति उत्तिष्ठति न स चित्रानुकूलं नास्ति उपविशति उपविशति बालकः गच्छति बालकः गच्छति बालकः पठति कृपया सर्वे अपि म्यूट मध्ये स्वयं अपि वदन्तु कृपया अस्तु बालकः पठति एकः अत्र वदतु अन्ये स्वगृहे वदन्ति बालकः लिखति बालकः लिखति बालकः खादति बालकः खादति खादति बालकः पिबति बालकः पिबति बालकः क्रीडति बालकः क्रीडति बालकः गच्छति बालकः गच्छति अहं गच्छामि बालकः गच्छति गच्छति पुरुषः गच्छति रामः गच्छति सीता गच्छति अहं गच्छामि बालकः पठति अहं गच्छामि बालकः लिखति अहं लिखामि बालकः खादति अहं खादामि बालकः पिबति अहं पिबामि बालकः क्रीडति अहं क्रीडामि महोदय एकनिमिषं तिष्ठतु सर्वे वदेयुः खलु माता एक एव वदति आमां नाम सर्वे म्यूट् मध्ये सन्ति एक एव वदति चेत् वरं नो चेत् इतस्ततः भवति न न अहं न उक्तवान् सः एव वदति वदन्ति गच्छ अस्तु अस्तु चिन्ता नास्ति एकवारं स्पष्टतया सर्वे उच्चारणं कुर्वन्तु गृहे गच्छामि गच्छामि अहं गच्छामि अहं गच्छामि अहं पठामि अहं पठामि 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 अहं लिखामि अहं लिखामि अहं खादामि अहं खादामि अहं खादामि अहं खादामि अहं पिबामि अहं पिबामि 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 अहं क्रीडामि अहं क्रीडामि क्रीडामि बालकः गच्छति बालकः गच्छति अहं गच्छामि अहं गच्छामि बालकः उपविशति बालकः उपविशति
अहम् उपविशामि अहम् उपविशामि बालकः उत्तिष्ठति बालकः उत्तिष्ठति अहम् उत्तिष्ठामि अहम् उत्तिष्ठामि बालकः पश्यति बालकः पश्यति अहम् पश्यामि अहम् पश्यामि महोदय संदेह अस्ति बालकः अहम् स्थाने अहम् बालकः गच्छामि अहम् बालिका गच्छामि ओ अहम् बालकः गच्छामि अहम् बालिका गच्छामि अस्तु पुनः संदेह बालकः गच्छति बालिका गच्छति सीता गच्छति गच्छति समानं वा बालकः गच्छति बालिका गच्छति समानं समानं भेदः नास्ति क्रियापदे नास्ति क्रियापदे लिंगभेदः नास्ति नास्ति ओ रामः गच्छति सीता गच्छति पार्वती गच्छति शिवः गच्छति बालकः गच्छति बालिका गच्छति बालिका पठति बालकः पठति छात्रः पठति छात्रा पठति शिक्षकः पठति शिक्षिका पठति भेदः नास्ति आम् आम् अस्तु अग्रे अस्तु पठति इति वदामि वा पठति इति वदामि वा पठति पठति गच्छति लिखति पठति पठति भवान् अहं गच्छामि अहं गच्छामि भवान् गच्छतु भवान् अर्थं गच्छतु अहं गच्छति अहं गच्छति न अहं गच्छामि अहं गच्छामि भवान् गच्छतु भवान् अर्थः किं भवान् त्वं मीरु इति अर्थः भवान् गच्छतु मीरु वेल्लंडि भवान् पठतु भवान् लिखतु ఒకసారి చెప్పండి ఏకవారం వదంతు భవాన్ గచ్చతు భవాన్ గచ్చతు భవాన్ పఠతు భవాన్ పఠతు భవాన్ లిఖతు భవాన్ లిఖతు భవాన్ ఖాదతు భవాన్ ఖాదతు భవాన్ పిబతు భవాన్ పిబతు అంటే ఒక్కసారి ఆజ్ఞ आज्ञा अथवा प्रार्थना प्रार्थना अर्थद्वये अत्र उपयोगं भवति भवान् गच्छतु प्रार्थना भवान् गच्छतु भवान् गच्छतु स्वरपरिवर्तने भेदः भवति यदि किञ्चित् आदेशरूपेण वदति चेत् भवान् गच्छतु इति आदेशः आज्ञा यदि पिता वदति चेत् आदेशः पुत्री वदति चेत् प्रार्थना भवान् गच्छतु इति आज्ञा वा भवान् गच्छतु ज्येष्ठः करोति आदेशः भवान् कृपया गच्छतु गच्छतवान् इति आज्ञा कृपया भवान् गच्छति तदना भवान् कृपया पिबतु ओ ఒక పదము చేత రెండు రెండు వాక్యాలు అబ్బో ఎంత సులభం అస్తు అనంతరం భవాన్ భవతి అపి భవాన్ భవతి భవాన్ పుంలింగే భవతి స్త్రీలింగే స్త్రీలింగే భవతి దీర్ఘ భవతి भवती गच्छतु चपणे करो भवती गच्छतु भवती पठतु भवती पठतु भवती लिखतु
भवती लिखतु भवती पिबतु भवती पिबतु इप्पुडु चेप्पंडि क्रीड धातुलु एमवुतुंदि भवति मगवाळ्ळकि गच्छते वस्तुदा महोदय पुंलिंगे भवान् प्रोजेक्ट टाइम लेसने हां मगवाळ्ळकि पुंलिंगे भवान् स्त्रीलिंगंलो भवति क्रियापदमु सामान्यमु ओकटिगा ओकटे उंटुंदि वेदः नास्ति वेदं उंडदु महोदय एकवचनमा इदि एकवचनम् ఒకరు ఒకరు ఉన్నప్పుడు ఒకరికి చెప్పాలనేటప్పుడు ఆదేశము గాని మీరు ఆజ్ఞ వేయాలనుకునేటప్పుడు భవాన్ గచ్చతు అని చెప్పవచ్చు మీరు నువ్వు వెళ్ళు అని మీరు వెళ్ళండి అట్లా క్రీడదాతు ఏమవుతుంది భవాన్ క్రీడతు భవాన్ క్రీడతు ఉపవిశతి ఏమవుతుంది భవాన్ ఉపవిశతు उपविशतु अहं तेलुगु भाषां न जानामि कृपया संस्कृतेन वदतु आम् तदेव आज्ञा यदा भवति तदा आज्ञा अथवा प्रार्थना हिंदी कृपया हिंदी में आज्ञा प्रार्थना चिंता नास्ति संदेह न भवति अग्रे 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 गच्छ एकक्षणं वयं सर्वेभ्यः म्यूट् कुर्मः पञ्चषट् जनेभ्यः अन्म्यूट् करोमि एकक्षणं क्षम्यताम् एकक्षणं आम् वेणुगोपालः तदेव अत्र वाक्यरचनां कर्तुं शक्नुमः वा मास्तु एवमेव वा भवान् अस्माकं द्वारा न न न भवान् गच्छतु तावदेव भवान् विद्यालयं गच्छतु तथा अस्ति वा आमां शक्यते शक्यते वाक्यानि वदतु चिन्तनम् अस्तु अहं कार्यालयं गच्छामि अहं कार्यालयं गच्छामि भवान् विद्यालयं गच्छतु पिता पुत्रं वदति पिता पुत्रं वदति अहं कार्यालयं गच्छामि भवान् विद्यालयं गच्छतु अहं अन्नं खादामि अहम् अन्नं खादामि भवान् खादतु अन्म्यूट् करोतु पद्मादि मद् अन्म्यूट् करोतु अन्नं खादतु अहं रामायणं पठामि माता रामायणं पठति भवान् रामायणं पठतु अग्रे ओके लिखति त्रिमलेश महोदय अन्म्यूट करोतु देवकी माता वाक्य रामः श्लोकं पठति अहं पुस्तकं पठामि भवती स्तोत्रं पठतु स्तोत्रं पठतु भवती देवः उत्तम पद्मावती माता पद्मावती माता अन्म्यूट् करोतु अत्र आस्क् टु अन्म्यूट् इति दर्शयति वयं क्लिक् कृतवन्तः भवान् पृच्छतु अन्येकोपि वक्तुं शक्नोति अहं गच्छामि भवान् लिखतु बालकः लिखति
किं लिखति इत्यपि बालकः पुस्तकं लिखति अहं पुस्तकं पठामि भवान् पुस्तकं लिखतु क्रीडाकारः क्रीडतु आम् भवन् न अहं जलं पिबामि भवती जलं पिबतु अहं जलं न पिबामि महोदय सह गच्छति कः गच्छति भवान् गच्छति अहं गच्छामि अहं गच्छामि स्त्रीलिङ्गे बालिका गच्छति सा गच्छति एषा गच्छति का गच्छति भवती गच्छति अहं गच्छामि नपुंसकलिङ्गे पश्यतु वाहनं गच्छति तत् गच्छति एतत् गच्छति प्रश्न किं गच्छति वाहनं गच्छति अहं गच्छामि इप्पुडु गच्छति स्थाने पठति स्थापयित्वा वाक्यानि वदन्तु बालकः पठति सः पठति एषः पठति सः पठति भवान् पठति अहं पठामि अन्ये स्त्रीलिङ्गे वदन्तु अन्ये बालिका आगच्छति सा आगच्छति वा एषा आगच्छति वा का आगच्छति भवती आगच्छति वा अहम् आगच्छामि कार्यं वाहनं गच्छति तत् गच्छति एतत् गच्छति किं गच्छति अहं गच्छामि वाहनम् आगच्छति वा पश्यन्तु पाठं पठति वा अद्य कक्षा अस्ति वा अस्ति भारतप्रधानि नरेन्द्रमोदी वा इत्यत्र प्रश्न अस्ति वा गच्छति वा पठति वा लिखति वा भवान् आचार्यः वा छात्रः वा इति प्रश्न अपि कर्तुं शक्नुमः अस्तु अग्रे एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव
दश दश एकादश एकादश द्वादश त्रयोदश द्वादश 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 त्रयोदश त्रयोदश चतुर्दश चतुर्दश दश पंचदश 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 पुनरे एकम एकम द्वे द्वे त्रीणि त्रीणि चत्वारि चत्वारि पंच पंच षड् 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 सप्त सप्त अष्ट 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 नव नव दश दश एकादश एकादश द्वादश द्वादश त्रयोदश त्रयोदश चतुर्दश चतुर्दश पञ्चदश पञ्चदश दश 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 त्रिंशत् त्रिंशत् चत्वारिंशत् चत्वारिंशत् पञ्चाशत् पञ्चाशत् षष्टिः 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 सप्ततिः सप्ततिः अशीतिः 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 नवतिः नवति नवतिः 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 शतं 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 रामः गच्छति अस्तु अग्रे के पठामि द्वयमस्ति महोदय समयः वदतु अहं शेर् करोमि पद्मावती माता कृपया सवायं मास्तु तत्र वदतु महोदय अस्तु वदामि अस्तु हरि ओम् తర్వాత చెప్పు మళ్ళీ ఫోన్ చేయ మంచి కాదు నా సమయం అభవత్ వేణు మహోదయ ధన్యవాద మహోదయ సర్వే ఛాత్ర సర్వే ధన్యవాద ఇది వదామ ధన్యవాద తిరుమలేష్ మహోదయ त्रिमलेश महोदय अन्म्यूट करोतु कृपया अस्मि अस्मि उत्तमम् उत्तमम् शक्यते वा शक्यते शक्यते आरम्भं क्रियताम् इदानीम् एकं गीतं नृत्यम् अनन्तरं गीतं नृत्यसहितगीतं पठामि वदतु महोदय चटक चटक गीतस्य नाम चटक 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 रे चटक चुं चुं पूजसि त्वं विहगा चटक चटक रे चटक चुं चुं पूजसि त्वं विहगा नीडे निवससि सुखेन दयसि नीडे निवससि सुखेन दयसि खादसि फलानि मधुराणि
खादसि फलानि मधुराणि विहरसि गम विहरसि विमले विपुले गगने विहरसि विमले विपुले गगने नास्ति जनः खलु वारयितुम् नास्ति जनः खलु वारयितुम् चटका चटका रे चटका चूं चूं पूजसि त्वं विहगा चटका चटका रे चटका चूं चूं पूजसि त्वं विहगा माता पितरः विहग मनस्कः एकाकी खलु खिन्नोऽहम् माता पितरः विहग मनस्कः एकाकी खलु खिन्नोऽहम् एहि समीपं चूं चूं मित्र एहि समीपं चूं चूं मित्र ददामि तुभ्यं बहुदान्यं ददामि तुभ्यं बहुदान्यं चटका चटका रे चटका चूं चूं घूजसि त्वं विहगा चटका चटका रे चटका चूं चूं घूजसि त्वं विहगा चनकं स्वीकुरु पिबरे नीरं चनकं स्वीकुरु पिबरे नीरं त्वं पुनरपि नट चूं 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 चनकं स्वीकुरु पिबरे नीरं त्वं पुनरपि नट चूं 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 तोषय मां कुरु मधुरालापं तोषय मां कुरु मधुरालापं पाठय पाठय मामपि पाठय मामपि तव भाषा चटका चटका रे चटका चूं चूं पूजसि त्वं विहगा चटका चटका रे चटका चूं चूं कूजसि त्वं विहगा चूं चूं कूजसि त्वं विहगा चूं चूं कूजसि त्वं विहगा उत्तमम् अभिनन्दनानि अभिनन्द बहु उत्तमम् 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 अस्ति सुन्दरं सुन्दरं सुन्दरम् अस्ति वदतु संस्कृतं वदतु संस्कृतं जयतु भारतम् अस्तु पद्मा पद्मावती माता आम् शृणोति वा शृणोमि माता इदानीं गीतिकाः वा आमां गीतिका इदानीं स्वाती भगिनी आं भगिनि अस्मि अस्तु आरम्भं करोतु आम् किं गीतं भगिनि स्फुरति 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 नक्षत्रम् मंगली माता अपि अस्ति खलु आम् आम् महोदये अनन्तरं भवत्याः एव आरम्भं करोतु स्वाति भगिनी आरभ्यताम् आम् स्फुरति स्फुरति नक्षत्रम् न दृश्यते वा दृश्यते नै किमपि न दृश्यते अत्र आमाम् आगच्छति माता सा अपि आगतवती स्लैड् शो अपि अस्ति आं भगिनि आं भगिनि आं वद आं प्रारम्भं करोमि वा आं करोतु स्फुरति स्फुरति नक्षत्रम् चित्रविचित्रम् नक्षत्रम् दूरे आकाशे दूरे दूरे आकाशे वज्रमिव प्रकाशते अनन्तरं गीतमस्ति स्थूलगणपति एकक्षणं
स्थूल स्थूल गणपति उदर भारत गणपति गजवदना गणपति अति सुंदर गणपति मोदकान् खादति सिद्धि बुद्धि ददाति पुनः एकवारं गायतु पुनः एकवारं स्थूल स्थूल गणपति उदर भरित गणपति गजवदना गणपति अति सुंदर गणपति मोदकान् खादति सिद्धि बुद्धि ददाति अनन्तरं गीतिका अस्ति चुकु चुकु शकटम् आयाति चुकु चुकु शकटम् आयाति दूरे दूरे गच्छन्तु स्थगना अनन्तरम् आरोहन्तु जो जो वत्से मारुदतु उष्णं क्षीरं पाययामि मधुरं मोदकं पूजयामि पुनः एकवारं चुकु चुकु शकटम् आयाति दूरे दूरे गच्छन्तु स्थगनानन्तरम् आरोहन्तु जो जो वत्से मारुदतु वत्से मारुदतु उष्णं क्षीरं पाययामि मधुरं मोदकं भोजयामि मुखमुद्घाटय असत्यं वदसि नाम्ब ओ मुखमुद्घाटय ओ कृष्ण कृष्ण आमम्ब मृत्तिका भुक्ता नाम्ब वदसि असत्यं नाम्ब मृत्तिका भुक्ता नाम्ब वदसि असत्यं नाम्ब मुखमुद्घाटय हा नमस्कारः धन्यवादः भगिनी उत्तमम् अस्ति माता इदानीं निमिषद्वयम् अहम् एकं वीडियो प्रदर्शयामि प्रदर्शयतु Thank you.
धन्यवादः माता अनन्तरम् अन्म्यूट् नास्ति भवती एव अन्म्यूट् कर्तुं शक्यते माता अन्म्यूट् करोतु पद्मावती माता हा इदानीम् आगतम् अनन्तरं कार्यक्रमः अनन्तरं सुमङ्गली भगिनी अस्ति सापि गीतिका आम् गायति तस्य गीतं प्रथमं गीतम् अस्ति किं माता तस्य अस्ति बालसुनक बालसुनक भगिनी अत्र अस्ति वा कृपया हस्तं प्रदर्शयतु नो चेत् वदतु सुमङ्गली भगिनी सुमङ्गली भगिनी अन्म्यूट् करोतु सुमङ्गली भगिनी आम् भगिनी आगच्छतु गायतु कृपया नमस्कारः बालसुनक बालसुनक किं करोति रे बालसुनक बालसुनक किं करोति रे बालसुनक बालसुनक किं करोति रे चोरस्य आगमने किं करोति रे चोरस्य आगमने किं करोति रे भौ भौ भश भौ भौ भशामि भौ भौ भशामि चोर आगते तस्य पादं गृह्णामि भौ भौ भशामि चोर आगते तस्य पादं गृह्णामि बालसुनक बालसुनक किं करोति रे बालसुनक बालसुनक किं करोति रे मार्जार मार्जार किं करोति रे मार्जार मार्जार किं करोति रे मूषकस्य आगमनेन किं करोति रे मूषकस्य आगमने किं करोति रे तूष्णीं तूष्णीं तिष्ठामि शब्दं न करोमि तूष्णीं तिष्ठामि शब्दं न करोमि मूषकं खादामि मार्जारा मार्जारा किं करोति रे चिक्रोड चिक्रोड किं करोति रे चिक्रोड चिक्रोड किं करोति रे फलस्य दर्शने किं करोति रे फलस्य दर्शने किं करोति रे शीघ्रं दवामि सर्वं खादामि
शीघ्रं गावामि सर्वं कदामि उदरपूर्णं पूरयतु उदरं पूरयितु बालकस्य बालसुनक बालसुनक किं करोति रे किं करोति रे धन्यवादः उत्तमम् अनन्तरकार्यक्रमं भगिनि इदानीं तु गीतानि समाप्तानि अनन्तरं किम् इदानीं किमस्ति किमपि कथा किमपि अस्ति वा गीतानन्तरम् अरुणा भगिनी अरुणा भगिन्याः उपदृष्ट अरुणा भगिनी आह्वयन् भगिनी देवकी भगिनी हरि ओम् अरुणा भगिनी अरुणा भगिनी आगतवती वा स्वाति भगिनी किमपि गीतं गायतु एकं द्वे गीतं गायतु आं गायामि एकम् एकम् आगच्छ द्वे द्वे स्वागतम् त्रीणि त्रीणि उपविश चत्वारि चत्वारि कुशलं किम् पञ्च पञ्च सह विशेषः षट् षट् कृपया कृपया वद सप्त सप्त दुग्धं पिबा अष्ट अष्ट पुनर्मिलामः नव नव नमस्ते दश दश राम राम कृष्ण कृष्ण राम राम हरि ओम् अरुणा भगिनी कृपया अन्म्यूट् करोतु अहं मास्क् टु अन्म्यूट् कृतवती भगिनी सिद्धा अस्ति वा आम् आगच्छति अहम् अन्म्यूट् कृतवती सा करणीयमस्ति इदानीं भवती भगिन्याः परिचयं करोतु अहम् अत्र प्रदर्शयामि अरुणा भगिन्याः स्लैड् अपि हरि ओम् हरि ओम् एतत् सत्रं स्वीकरोति श्रीमती उपद्रष्ट अरुणश्रीः भगिनी एषा पञ्चविंशतिवर्षेभ्यः संस्कृतभारत्याः कार्यकर्त्री अस्ति अनेकानि दशदिनशिबिराणि चालितवती बालकेन्द्राणि अपि बहु सम्यक् रूपेण चालितवती एतस्याः गृहमेव संस्कृतगृहम् आन्ध्रप्रदेशस्य बालकेन्द्रप्रमुखरूपेण इदानीं भगिन्याः दायित्वम् अस्ति इदानीं भगिनी सत्रं स्वीकरोति भगिनी सत्रं स्वीकरोतु इति प्रार्थयामि आं वा एकनिमिषम् इदानीं पृच्छतु भगिनि अहम् अन्म्यूट् इति पृष्टवती आस्क् टु अन्म्यूट् इति एषा भगिनी उपद्रष्टा वेङ्कटरमणमूर्तिमहोदयस्य धर्मपत्नी अपि अस्ति एषा एतस्याः गृहे अन्म्यूट् करोमि आगच्छति वा अरुण अरुगोण्डं मधुसूदन नास्ति खलु केवलम् अरुणा एव तदपि कृतवती
आम् अस्तु भगिनि आम् अस्तु भगिनि ओ सम्यक् म्यूट् जातं भगिनि आगच्छतु इदानीम् आगतं वा आम् आम् श्रूयते भगिनि आगच्छतु धन्यवादः सर्वेभ्यः नमस्काराः प्रायशः अहम् अत्र सर्वान् तु न जानामि कानिचन परिचयं तु अस्ति मम इदानीम् अत्र कैपा पद्मावती भगिनी दृश्यते भगिनी नमस्कारः अन्येषां कृते अपि मम नमस्काराः इदानीं वयम् अत्र समागताः संस्कृतभारत्याः बालकेन्द्रप्रशिक्षणवर्गे शिक्षणप्रशिक्षणवर्गे बालकेन्द्रद्वारा वयं कथं संस्कृतं गृहं निर्मातुं शक्नुमः इति वयं सम्यक् बालकेन्द्रं चालयामः तस्य फलितं संस्कृतगृहमेव स्वानुभवमस्ति अहं तु बहु वर्षेभ्यः बालकेन्द्रं चालयन्ती अस्मि तत् सर्वे जानन्ति एव अत्र बालकेन्द्रं प्रति माता वा पिता वा आगच्छतः आगत्य तत् अत्र उपविशन्ति बालैः सह उपविशन्ति अहमेव पृच्छामि कृपया भवन्तः अपि अत्र उपविशन्तु बालः किं पठति तत् पश्यन्तु पाठशालायां तु भवन्तः गन्तुं न शक्नुवन्ति अत्र तु अवकाशः अस्ति कृपया आगच्छन्तु भवन्तः अपि इदानीं बालाः इति मत्वा अत्र उपविशन्तु आनन्देन पश्यन्तु इति ते आगच्छन्ति उपविशन्ति परन्तु एकं विषयं वदामि बालाः अग्रे उपविशन्ति मातापितरौ पृष्ठे उपविशन्ति एवम् अस्ति प्रतिदिनं पश्यन्ति कदाचित् न शक्यते चेत् न आगच्छन्ति परन्तु प्रतिदिनम् आगच्छन्ति पश्यन्ति एवं परिचयम् इत्यादिकं दृष्ट्वा अनन्तरं किञ्चित् लघुसम्भाषणम् इत्यादिकं दृष्ट्वा बहु आनन्दं प्राप्नुवन्ति अरे मम पुत्रः सम्भाषणं करोति मम पुत्री संस्कृते सम्भाषणं करोति ओ एतत् तावत् सुलभं वा इति अहम् एकमेव वाक्यं वदामि संस्कृतभाषा केषाम् अस्ति अस्माकं भाषा वा नो चेत् वैदेशिकानां भाषा वा अस्माकमेव तर्हि अस्माकं कृते न आगच्छति चेत् अन्येषां कृते आगच्छति वा इदानीं पश्यन्तु वयं जर्मनी देशीयाः नो चेत् अन्य देशविषये वयं वदन्तः स्मः तत्र भगवद्गीतां पठन्ति अत्र एतत् पठन्ति इति तेषां कृते एव आगच्छति अस्माकृते न आगच्छति वा अवश्यम् आगच्छति अस्माकं मातृभाषा अस्ति संस्कृतभाषा अस्माकं मातृभाषा अस्ति इति प्रतिदिनं मम अहं तु अत्र प्रतिदिनं चालयामि सोमवासरतः शनिवासरपर्यन्तं प्रतिदिनं चालयामि बालकेन्द्रम् अत्र ये ये आगच्छन्ति सर्वं शृण्वन्ति केचन तु आगन्तुं न शक्नुवन्ति कार्यालयं गच्छन्ति किल आगन्तुं समयः न भविष्यति इति परन्तु बालाः गृहं गत्वा तत्र संस्कृते भाषणं कर्तुं प्रयत्नं कुर्वन्ति संस्कृते एवं मम नाम भवतः नाम भवत्याः नाम अनन्तरं किम् अस्ति वस्तूनां परिचयं वा क्रियापदानां परिचयं वा एतत् सर्वमपि ते कुर्वन्ति गृहं गत्वा भोजनसमये प्रत्येकतया तत्र भोजनसमये तत्र उपविश्य प्रथमम् अहं तत्र एकं विषयं वदामि कृपया मम्मी डाडी इति मा वदन्तु इदानीं सर्वेषां कृते बहु अभ्यासः अस्ति प्रतिगृहे अपि वयं पश्यामः मम्मी डाडी इति बहु अभ्यासः जातः तत् कृपया मा वदन्तु इति साक्षात् ज्येष्ठानां कृते एव वयं वदामः एवं ततः आरभ्य वयं गृहे भाषणं वयं प्रारम्भः कुर्मः एवमस्ति अनन्तरम् अत्र परिचयं भोजनविषये तत्र गत्वा अम्बा नो चेत् किं जननी
स्थालिका स्थालिका दर्शयन्ति अहं तत् वदामि यदा भोजनं कुर्वन्ति तदा प्लेट मा वदन्तु ग्लास मास्तु अन्न अन्नं वदतु स्थालिका वदतु चषकः वदतु एवं नो चेत् रैस् आवश्यकम् इति वदन्ति रैस् रैस् खादन्ति वा अन्नं खादन्ति वा ते किं वदन्ति झट् इति छात्राः अन्नम् इति वदन्ति अतः वयम् एवं किञ्चित् किञ्चित् संस्कृते भाषणं कुर्मः गृहे इति आमाम् अहं करोमि इति वदन्ति असौ अनन्तरदिने अहं पृच्छामि कोऽपि गृहे भाषणं कृतवान् वा ह्यः इति द्वित्राः वदन्ति अहं कृतवान् अहं कृतवती इति अस्तु उत्तमं श्वः अद्य पुनः भाषणं कृत्वा श्वः आगत्य वदन्तु किं किं भाषणं कृतवन्तः इति इदानीं सर्वेषां कृते अहम् उक्तवती किल ते तद् एका क्रीडा इति मत्वा ते ओ एवम् अहमपि किञ्चित् भाषणं कृत्वा श्वः आगत्य वदामि तत्र स्पर्धा अस्ति स्पर्धा इव अस्तु अहमपि भाषणं करोमि इति ते गृहं गत्वा भाषणं कर्तुं प्रारम्भं कुर्वन्ति एवं प्रथमं जननी एव भाषणं श्रोतुं शक्नोति यतः जनन्याः समीपे एव बालाः अधिकसमयं यापयन्ति अतः जनन्याः समीपे अधिकभाषणं कुर्वन्ति एवमस्ति अनन्तरं परिचयं परिचयं मम नाम भवतः नाम भवत्याः नाम इत्यादिकं वदन्ति वस्तूनां वदन्ति गच्छति आगच्छति अहं गच्छामि अहम् आगच्छामि आवश्यकं मास्तु ददातु स्वीकरोतु क्रियापदानां महत्व उपयोगं प्रयोजनं च अस्ति बालकेन्द्रे क्रियापदानाम् अनन्तरं वस्तूनां परिचयं द्वयमपि अस्माभिः तत्र अवश्यं करणीयं तत्र प्रतिदिनं पञ्चवाक्यानि नो चेत् पञ्चपदानां परिचयं वयं कारयामः पश्यन्तु किमस्ति एवमेव चषकः नो चेत् किमपि पुस्तकं अनन्तरं लेखनी अङ्कनी इत्यादिकं वस्तूनि दर्शयामः अनन्तरं वाचयामः अवश्यं ते गृहं गत्वा पुनः कुर्वन्ति अनन्तरं सङ्ख्याविषये अपि एतत् सर्वमपि यत् यत् ते अत्र बालकेन्द्रे शृण्वन्ति तत् गृहं गत्वा उपयोगं कुर्वन्ति एतेन गृहे संस्कृतवातावरणं बालाः कल्पयन्ति संस्कृते वातावरणं कल्पयन्ति अज्ञात्वा एव गृहे सर्वेपि संस्कृते भाषणं कर्तुं प्रयत्नं कुर्वन्ति अद्य अहं संस्कृते भाषणं करोमि प्रातः अष्टवादनतः नववादनपर्यन्तम् इति तत्र समयसारणी नास्ति यदा सर्वेपि मिलित्वा एकत्र उपविशन्ति नो चेत् किमपि कार्ये भवन्ति तदा संस्कृते भाषितुं प्रयत्नं कुर्वन्ति यत् यत् वयं बालकेन्द्रे पाठयामः तत् ते सर्वं श्रुत्वा गृहे वदन्ति तत् सर्वं पुनः ज्येष्ठाः अपि अनुकरणं कुर्वन्ति तदेव भाषितुं प्रयत्नं कुर्वन्ति एवम् अत्र विजयवाटिकायाम् अहं तु विजयवाटिकायाम् अस्मि अतः विजयवाटिका विषयम् अहं प्रथमं वदामि अत्र विजयवाटिकायां बालकेन्द्रद्वारा बहूनि गृहाणि संस्कृतगृहाणि जातानि कथम् इत्युक्ते अहं पूर्वमेव उक्तवती माता वा पिता वा आगच्छतः तत्र उपविशतः शृणुतः एवम् इदानीं मातापितरौ इत्युक्ते ज्येष्ठाः एव अत्र बालकेन्द्रं चालयन्ति इदानीं बालकेन्द्रं
यदा भवन्तः आगतवन्तः अत्र शिक्षणप्रशिक्षणार्थम् एवमेव अत्र आगत्य यत् ते संस्कृतं पठितवन्तः तद् इदानीं शिक्षणद्वारा किञ्चित् शिक्षणं स्वीकृत्य इदानीं पाठयन्तः सन्ति. कानिचन उदाहरणानि इदानीम् अहं दर्शयामि. एवं रामशब्दम् अस्ति, वयं रामशब्दमपि पाठयामः बालकेन्द्रे. रामः, रामो, रामः. एकः अस्ति बहु कोलाहलं करोति, सः गृहं गत्वा तस्य अग्रजः अस्ति, अन्ना अन्नौ अन्नाः इति सः वदन् अस्ति गृहे. एवं प्रयोगं कुर्वन्ति, किमपि वा ते शृण्वन्ति तत् गत्वा गृहे प्रयोगं कुर्वन्ति. चषकः इति अहम् उक्तवती, सः किम् उक्तवान्? बालकः नो चेत् रामः इति उक्तवती माने, अतः इदानीं शृणोतु, अहमपि वदामि. चषकः, चषकौ, चषकाः, उत्तमं, बहु सम्यक् उक्तवान् इति. माने मां श्लाघनं कृतवती, अतः अन्ये बालाः अपि वक्तुं प्रयत्नं कुर्वन्ति इति एषा इतोपि वदन् अस्ति. एवम् अन्य बालिका अपि उत्थाय सा अपि अन्यदेकं वक्तुं प्रयत्नं कुर्वन्ती अस्ति. एवं तत्र ते नूतनतया यद्यत् वयं पाठयामः तद् विहाय नूतनानि अपि ते पाठयितुं वक्तुं प्रयत्नं कुर्वन्ति. तत्र वयम् आक्षेपणं न कुर्मः, उत्साहं प्रोत्साहं दद्मः. एवमस्ति. अनन्तरं गीतानां विषये किञ्चित् एकं निमिषम् अहम् एकं वीडियो दर्शयामि. इदानीम् एकं लघु वीडियो दर्शयामि अहम्. भगिनी श्रूयते वा? आं भगिनी श्रूयते. हरि ओं भगिनी, अहं सम्यक् अस्मि. भवती कथमस्ति? अहं सम्यक् अस्मि. किं करोति भवती? अहं क्रीडामि. मम समीपे बहूनि वस्तूनि सन्ति. भवती अपि क्रीडति वा? आम्, अहमपि क्रीडामि. प्रथमं वदतु, भवत्याः समीपे कानि वस्तूनि सन्ति? अहं वदामि. दर्शयतु. दर्पणे मुखं पश्यतु. इतोपि चषके जलम् अस्ति वा? तालः अस्ति. कुञ्चिका कुत्र अस्ति? शबशेन खादति वा? दर्शयतु, सम्यक् दर्शयतु. धनस्यूते धनम् अस्ति वा? दर्शयतु, दर्शयतु, धनं दर्शयतु.
स्यूतः भवत्याः एव उत्तमम् दृष्टवन्तः वा गृहे बालाः कथं क्रीडारूपेण संस्कृत उपयोगं कुर्वन्ति एवं बालकेन्द्रस्य उपयोगं पश्यन्तु मूलं बालकेन्द्रद्वारा संस्कृतगृहं कर्तुम् अनन्तरम् अन्यद् अस्ति वयं परिचयं कारयामः परिचयं मम नाम भवतः नाम भवत्याः नाम एषः सः इत्यादिकं वयं कुर्मः तत्रापि एकः बालकः गृहं गत्वा किं कृतवान् किं कृतवान् सः एतत् वीडियो एकवारं पश्यन्तु नमस्ते मम नाम विजय कार्तिक एषा मम अनुजा अभिरामी एषः मम अनुजः विष्णु मम नाम विष्णु अभिरामी गीतं गायति सुरति नक्षत्रं पुरति पुरति नक्षत्रं चित्रविचित्रं नक्षत्रं चित्तविचित्रं नक्षत्रं दूरे दूरे आकाशे दूरे दूरे आकाशे वज्रतदृशं प्रकाशते वज्रतदृशं प्रकाशते हरि ओम् हरि ओम् भगिनि हरि ओम् हरि ओम् भगिनि श्रूयते इदानीं वयं यत् वयं परिचयम् अत्र पाठयामः बालाः किं कुर्वन्ति गृहं गत्वा गृहे परिचयम् अनुजै सह नो चेत् अग्रजेन सह तत्र सः प्रयोगं करोति तत् ज्येष्ठाः शृण्वन्ति इदानीं मम कृते ज्येष्ठाः दूरवाणीं कुर्वन्ति भगिनी नो चेत् मान्ये मम नाम इति मम बालकः उक्तवान् अहं किं वदामि अहं गच्छामि इति सः वदति इदानीं सः बालः अस्ति अहं ज्येष्ठः अस्मि मम कृते अपि तदेव वाक्यम् आगच्छति वा एवम् अनन्तरं संस्कृतगृहे इदानीं बालकेन्द्रं प्रति सरला सुगमा इत्यादिकमपि बालाः लिखन्ति परीक्षां लेखितुम् अत्र ज्येष्ठाः अपि बहु उत्साहं दर्शयन्ति यदा एतत् एनं परीक्षां लेखितुं ज्येष्ठाः आगतवन्तः तदा अन्यान् दृष्ट्वा अरे एषा संस्कृते भाषां करोति अन्यं मातरं दृष्ट्वा आं सा संस्कृतं पठितवती बालैः सह सापि पठितवती इति ओ एवं वा तर्हि अहमपि मम पुत्रेण सह श्वः आरभ्य अहमपि संस्कृते भाषणं करोमि इति एवम् एकः भाषणं करोति चेत् तं वा दृष्ट्वा अन्यः अपि भाषितुं प्रयत्नं करोति इदानीं संस्कृतगृहं निर्माणं प्रारम्भे अस्ति किञ्चित् भाषणं कर्तुं ते प्रयत्नं कुर्वन्तः सन्ति प्रथमं वयं किं कुर्मः अत्र परिचयम् इत्यादिकम् अनन्तरं वस्तुप्रदर्शिनी
क्रियापदानां अनन्तरं श्लोकानाम् अपि श्लोकान् वयं वदामः प्रातरारभ्य सायङ्कालपर्यन्तं रात्रौपर्यन्तं कस्मिन् समये कः श्लोकः भवतु इति एवं सर्वं ते अत्र पठन्ति अनन्तरं कण्ठस्थं कुर्वन्ति तदेव गृहे अपि ते वदन्ति इदानीं करोना कालः अस्ति वसन्तकालः इति एवं करोना कालः अस्ति इदानीम् इदानीं गृहे सर्वेपि मिलित्वा भोजनं कुर्वन्तः सन्ति मध्याह्नसमये ज्येष्ठः वदन्ति मम पुत्रः भोजनसमये सम्यक् उपविश्य सः भोजनमन्त्रं वदति वयं तं दृष्ट्वा वयमपि प्रारम्भं कृतवन्तः अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे इत्यादिकं ते वदन्तः सन्ति एवं यत् यत् वयं बालकेन्द्रे पाठयामः तत् सर्वमपि ज्येष्ठाः पुनः वक्तुं नो चेत् अनुकरणं कर्तुं ते प्रयत्नं कुर्वन्ति अतः यदा वयं बालकेन्द्रे पाठयामः अहं केवलं बालानां कृते एव अहं पाठयामि इति न चिन्तनीयम् अस्माभिः सर्वे वदन्ति अद्यतनबालाः श्वस्तनपौराः परन्तु अद्यतनपौराः अपि बालान् दृष्ट्वा वदन्ति अतः संस्कृतगृहाणां गृहनिर्माणार्थं बालकेन्द्रम् एकं कारणम् अस्ति अत्र अहम् एकम् इदानीं वीडियो दर्शितवती किल प्रथमं सा बालिका मधुलिका इति अत्र बालकेन्द्रं प्रति आगतवती अनन्तरं तस्याः रुचिं दृष्ट्वा माता आगतवती सा अनन्तरकाले अत्र शिक्षणमपि स्वीकृतवती अस्माकं प्रशिक्षणम् इदानीं सा बालकेन्द्रं चालयति बालकेन्द्रं चालयति आन्लैन् माध्यमे अनन्तरं गृहसमीपे अपि इतः पूर्वं सा बालकेन्द्रं चालितवती एवं कार्यकर्तॄणामपि निर्माणं भविष्यति बालकेन्द्रद्वारा कार्यकर्तॄणां निर्माणमपि भविष्यति एवम् अनन्तरं वयं गीतानि पाठयामः पूर्वं महोदय एकं गीतं गापितवान् एवमेव वयम् एकः शृगालः नो चेत् मम माता देवता इत्यादिकं वयम् अत्र गापयामः एवम् एकं गीतम् अत्र श्रुत्वा बालो द्वौ अपि गृहं गत्वा कथं ते कृतवन्तौ एकवारं पश्यन्तु एकः शृगालः वनं गच्छति सः वनं गच्छति पिपासा तस्य बुभुक्षा पिपासया च वनं गच्छति सः वनं गच्छति तत्र गच्छति किमपि न लभते इतोपि गच्छति किमपि न लभते शान्तः जायते हीनः जायते शान्तः जायते खिन्नः जायते किं च करोति सः किं च करोति वामतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति खेदः जायते तृषा जायते खेदः जायते तृषा जायते किं च पश्यति सः किं च पश्यति पश्यति द्राक्षालतां सः पश्यति द्राक्षाफलम् उपरि उपरि लतासु दृश्यते च तत्फलम् अनुक्षणं तन्मुखे रसः जायते
अनुक्षणं तन्मुखे रसः जायते किं च करोति सः किं च करोति एकवारं उत्पतति द्विवारं उत्पतति त्रिवारं उत्पतति पुनः पुनः उत्पतति खेदः जायते तस्य श्रमः जायते खेदः जायते तस्य श्रमः जायते आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् इत्येवं कथयति फलायते इत्येवं कथयति फलायते भगिनी आम् आं भगिनि मामपि म्यूट् करोति भगिनि अस्तु एवं वयम् इदानीम् एका भगिनी गीतं गापितवती लघुगीतिकां बालशुनक बालशुनक किं करोति रे बालशुनक बालशुनक किं करोति रे किं चोरस्य आगमने किं करोति रे चोरस्य आगमने किं करोति रे भौ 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 भषामि भौ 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 भषामि चोरागते तस्य पादं गृह्णामि तस्य पादं गृह्णामि चोर आगते एवं बालाः क्रीडनसमये अपि एताः लघुगीतिकाः एव इच्छन्ति अन्य अन्यक्रीडानपि न इच्छन्ति एवं लघुगीतिकान् वदन्तः बालाः क्रीडन्ति अनन्तरमस्ति मार्जाला मार्जाला किं करोति रे एतादृशगीतिकाः बहु इच्छन्ति बालाः तत्र अनन्तरं चुकु चुकु शकटम् आयाति प्रथमकक्षा द्वितीयकक्षा तृतीयकक्षा छात्राः अहं बहु आश्चर्यम् अनुभवामि अत्र बालाः चुकु चुकु शकटं तत् तेलुगुभाषायाम् अस्ति तत् भवन्तः जानन्ति वा इत्युक्ते एवं वा नास्ति इति वदन्ति कथम् इत्युक्ते गृहे तदपि न पाठयन्ति वा इति आश्चर्यं बहु आश्चर्यं मम तु एवं चुक्कु चुक्कु शकटम् आयाति दूरं दूरं गच्छन्तु स्थगन अनन्तरम् आरोहन्तु एतत् इदानीम् अहं न वदामि प्रायश भवन्तः श्रुतवन्तः एतत् एषा लघुगीते किमर्थम् इत्युक्ते तत्र शृण्वन्तु कोष्णं क्षीरं पाययामि इति आगच्छति सामान्यतया वयम् उष्णं वदामि नो चेत् शीतलम् इति वदामः तावदेव किल कोष्णम् इति पदस्य तु प्रयोगं वयं न कुर्मः एवं लघुगीतिकाद्वारा ते नूतनपदानां परिचयं भविष्यति तेषां कृते इदानीं बालाः अहं प्रातः कोष्णं क्षीरं पीतवती मम माता उष्णं क्षीरं न दत्तवती इति बालकेन्द्रे वदन्ति इति पदपरिचयम् अतः गीतिकानां द्वारा वयं पदपरिचयं कुर्मः गृहे अपि अम्ब जलं कोष्णम् अस्ति शीतलम् आवश्यकम् इदानीं कोष्णं जलं मास्तु इति प्रत्येकपदस्य अपि गीतिकानां द्वारा वयं परिचयं कारयामः यदा वयं गीतिकान् वयं पाठयामः तत्र कुत्रचित् पदानाम् अर्थमपि वदामः अनन्तरं हस्तकुटुम्बं हस्तकुटुम्बं वदामः तत्रापि अनुजः अग्रजः इत्यादिकं वयं वदामः इदानीं गृहे सोदरी किं वदति अनुजे आगच्छतु अग्रजे उपविशतु इति आह्वानं हस्तकुटुम्बं द्वारा
वयं तत्र अग्रजः ज्येष्ठा पुत्री दीर्घतमा तस्याः भगिनी मनोरमा इत्यादिकं वयं पाठयामः तत्र एकं कुटुम्बं कथं भविष्यति इति वयं तत्र पाठयामः अनन्तरं सा बालिका वदति मम एकः अग्रजः अस्ति मम एकः अनुजः अस्ति एवं वदन्ति तर्हि किं वा आह्वयति अहं तु नाम्ना आह्वयामि किमपि नाम भवति सीता गीता किमपि नैव नैव नाम्ना वयं नाह्वयामः अग्रजे इति आह्वयतु इति गृहं गत्वा तदपि प्रयोगं कुर्वन्ति प्रत्येकतया यत् वयं वदामः तत् सर्वमपि ते गृहे प्रयोगं कुर्वन्ति अनन्तरं सङ्ख्याः सन्ति सङ्ख्याः एकं द्वे त्रीणि चत्वारि तस्य प्रयोगम् अपि कुर्वन्ति अनन्तरं सम्भाषणं यदा वयं इदानीं पश्यन्तु अत्र द्वौ बालौ गृहे इदानीं करोना कालः किल अतः गृहे कथं कालयापनं कुर्वन्ति द्वौ कथं कुरुतः पश्यन्तु नमस्कारः आगच्छतु उपविशतु श्रीदत्ता किमभवत् मह्यं बहु शिरोवेदना अस्ति अहम् एकं गुलिकां ददामि स्वीकरोतु दिनत्रयं स्वीकरोतु आम् धन्यवादाः हरि ओं धनम् एकनिमिषम् आम् अस्ति हरि ओं गुलिकां नयतु क्षम्यताम् वयं शिष्टाचारं वयं वदामः किल धन्यवादाः आगच्छतु उपविशतु स्वागतं शुभोदयः इत्यादिकं वयं वदामः तत्र तस्य प्रयोगं बहुत्र गृहेषु इदानीम् अभ्यासः जातः तस्य प्रयोगः बहु कुर्वन्तः सन्ति इदानीं यदा ते दूरवाणीं कुर्वन्ति पूर्वं हलो हलो मान्ये हलो इति वदन्तः सन्ति हलो मास्तु हरिः ओम् इति वदन्तु इति हरि ओम् इति इदानीं थ्याङ्क् यू अपि गतं थ्याङ्क् यू नास्ति धन्यवादाः वदन्ति सोरि सोरि अपि गतम् इदानीं सोरि अपि नास्ति क्षम्यताम् इति यदा वयं किञ्चित् उत्साहेन पाठयामः तत्र तु बहु उत्साहं दर्शनीयमेव बालकेन्द्रचालने यदि वयम् उत्साहेन न पाठयामः ते कथं शृण्वन्ति तत्र तेषां किञ्चित् रुचिः भवेत् इत्युक्ते अस्माभिः प्रथमं तत्र उत्साहं दर्शनीयः भवति एवं प्रथमं शिष्टाचारं कथं वयं पाठयामः सामान्यतया यद्यत् इदानीन्तनकाले वयं प्रयोगं कुर्मः तदेव हल्लो हल्लो मास्तु हरि ओं वदतु हल्लो हल्लो मास्तु हरि ओं वदतु टाटा गुड् बै मास्तु राम राम टाटा गुड् बै मास्तु राम राम वदतु टाटा गुड् बै मास्तु राम राम वदतु पूर्वम् उक्तवती अहं राइस राइस मास्तु अन्नम अन्नम वदतु राइस राइस मास्तु अन्नम अन्नम वदतु मम्मी डैडी मास्तु जनकः जननी वदतु मम्मी डैडी मास्तु जनकः जननी वदतु एवं बहुनि वयं वक्तुं शक्नुमः थैंक यू नास्ति यदा वयं आङ्ग्लपदम् उपयोगं कुर्मः तस्य शैल्यामेव वयं वदामः थैंक यू नास्ति थैंक यू मास्तु धन्यवादाः वदतु थैंक यू मास्तु धन्यवादाः वदतु अन्तिमे संस्कृत मास्तु संस्कृतं वदतु
संस्कृत संस्कृत मास्तु संस्कृतं वदतु एवम् इदानीम् एतत् पाठन अनन्तरं बालाः किं वदन्ति टाटा बाबे वदन्ति वा राम राम वदन्ति वा राम राम वदामः राम राम एव वदन्ति गृहे अपि राम राम एव वदन्ति एकः पिता दूरवाणीं कृतवान् मान्ये इदानीन्तनकाले मम गृहे थैंक यू न वदति टाटा बैबे न वदति पूर्वं तु मां डैडी डैडी इति आहूतवान् मम पुत्रः इदानीं मां नाना नो चेत् जनकः इत्येव माम् आह्वयति यदा अहं कार्यालयं गच्छामि तदापि सः राम राम इति वदति तत् श्रुत्वा अहं बहु आनन्दं प्राप्नोमि मम पार्श्वस्थः अपि तद् श्रुत्वा किं वदति भवतः पुत्रः इति पृच्छति अहम् उक्तवती एवं सः संस्कृतं पठति इति ओ तर्हि वयमपि संस्कृतं पठामः इदानीं तस्य गृहे संस्कृते भाषणं कुर्वन्ति संस्कृतगृहम् अस्ति एकवारमेव संस्कृतगृहनिर्माणं न भविष्यति शनैः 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 संस्कृतगृहनिर्माणं भविष्यति अतः बालकेन्द्रद्वारा वयं बाल संस्कृतगृहनिर्माणं कर्तुं शक्नुमः तद् इदानीं निरूपितमपि अस्ति इदानीम् अत्र बालो द्वौ आगतवन्तौ किल तयोः माता अपि बालकेन्द्रं चालयति छाया भवानी इति पूर्वम् एका बालिका आगता वस्तूनां परिचयं कृतवती तस्याः माता झान्सी लक्ष्मी इति सा एकां पाठशालायां कार्यं करोति अध्यापिका अस्ति सापि बालकेन्द्रं चालयति इदानीम् अन्यत् एकं वीडियो अहं दर्शयामि प्रथमम् एका बालिका आगतवती बालकेन्द्रं प्रति तां दृष्ट्वा अग्रजा आगतवती इदानीं द्वयोः द्वाभ्यां भाषणं श्रुत्वा माता शिबिरं प्रति आगतवती तिसॄणाम् अपि भाषणं श्रुत्वा मातामही आगतवती पश्यतु तावदेव इतोपि अग्रे न गच्छामि तिसॄणां भाषणं श्रुत्वा इदानीं मातामही अपि भाषणं करोति संस्कृते अनन्तरं मातामही बालकेन्द्रं चालयति इदानीं ये सम्यक् संस्कृतं भाषणं कर्तुं शक्नुवन्ति ते सर्वे अपि इदानीं बालकेन्द्रं चालयन्ति ये तेषां बालान् बालकेन्द्रं प्रति प्रेषितवन्तः तेषां गृहे ज्येष्ठाः बालकेन्द्रं चालयितुम् इदानीं सर्वे सिद्धाः सन्ति अहं तु बहु आनन्दं प्राप्नोमि एतत् सर्वमपि संस्कृतभारत्याः जयमेव संस्कृतभारत्याः चित्रं यत् अस्ति योजना या अस्ति तद् अनुगुणम् इदानीं सर्वमपि गच्छति अहम् एकं वीडियो दर्शयामि इति उक्तवती किल अहं तद् दर्शयामि अतः वयं यदा बालकेन्द्रे वयं पाठयामः इदानीं पश्यन्तु इदानीम् आन्लैन् माध्यमे वयं पाठयन्तः स्मः बालस्य पार्श्वे मम गृहकार्यम् अभवत् इदानीम् अहं भगिन्या क्रीडामि अग्रजे त्वं किं करोषि भवत्या न दृश्यते वा अहं गृहकार्यं करोमि आमाम् अग्रजे कृपया इदानीं मया क्रीडतु नानुजे मम बहु गृहकार्यम् अस्ति अहं न कृतवती चेत् मम अध्यापिका मां ताडयति किन्तु मम गृहकार्यम् अभवत् खलु इदानीं मया क्रीडतु अनन्तरं लिखतु नानुजे बहु गृहकार्यम् अस्ति अद्य अहं न क्रीडामि भवत्या मया क्रीडनीयम् आगच्छ आगत्य मया क्रीडा अहं गृहकार्यं करणीयम्
मीनाक्षी त्वं किं कृतवती अहं किमपि न कृतवती केवलं मया क्रीडतु इति पृष्टवती रचना नास्ति यत् इदानीं माता बालिकयोः मध्ये अभवत् तत् पूर्वरचना नास्ति सहजतया ते उक्तवत्यः इदानीं पश्यतु बालाः अपि कथं सम्यक् वदतः तावत् सम्यक् ते वक्तुं शक्नुवन्ति बालकेन्द्रद्वारा केवलं बालकेन्द्रद्वारा एव अहम् इदानीं निश्चयेन धैर्येण आनन्देन वदामि अहम् बालकेन्द्रस्य बहु प्रभावः भविष्यति एतानि सर्वाणि अपि उदाहरणानि तदर्थमेव अहं दर्शयामि भवन्तः जानीयुः इति एवम् इदानीम् एतस्याः मातामही अपि अस्ति अहम् उक्तवती किल सापि बालकेन्द्रं चालयति सापि बहु उत्तमतया भाष्यं करोति इदानीं गृहपरिसरे अपि किञ्चित् संस्कृतवातावरणस्य प्रभावः दृश्यते तत्र एवमस्ति अनन्तरं तत्र योगासनमपि वयं कुर्मः इदानीं साक्षात् बालकेन्द्रं नास्ति इति कारणतः आन्लैन् माध्यमे प्रचलति इति कारणतः वयं साक्षात् कानिचन तु दर्शयितुं शक्नुमः सर्वान् तु न शक्यते कानिचन दूरात् किञ्चित् एतत् केमेरा स्थापयित्वा दूरे स्थापयित्वा वयं तदपि दर्शयितुं शक्नुमः यतोहि आरोग्यार्थं गृहे आरोग्यार्थं योगासनमपि करणीयम् इति अतः एवमपि अस्ति अनन्तरं सङ्ख्यानाम् अपि तत्र उपयोगं कुर्वन्ति प्रतिदिनं वयं सङ्ख्यानाम् उपयोगं कुर्मः एव समयः अरे इदानीं चतुर्वादनम् अस्ति इतोपि बहु आतपः अस्ति चतुर्वादने अपि माता मम कृते पञ्च लड्डुकानि ददातु पश्यन्तु नो चेत् फैव् लड्डुकानि ददातु इति वदन्ति अद्यतन काले किम् अस्ति अधिकतया आङ्ग्लभाषायाः प्रभावः अस्ति दोषः कस्य इति अपि चर्चा अपि नास्ति इदानीं परन्तु वयं संस्कृते यत् वयं पाठयामः बालकेन्द्रे तत् सर्वम् अपि तत्र गृहे प्रयोगं कुर्वन्ति तस्य आधारेण संस्कृतगृहं भवितुं शक्नोति
इदानीं मम एकः अनुभवः अस्ति द्वौ बालौ प्रतिदिनं बालकेन्द्रं प्रति आगच्छतौ तस्य तयोः माता बालकेन्द्रं प्रति आनयति किञ्चित् समयं सा अत्र उपविश्य पुनः गत्वा आगच्छति आसीत् किञ्चित् कालम् एवं जातम् इदानीम् आन्लैन् माध्यमे चलति किल मार्च् मासे एव अहं प्रारम्भं कृतवती आन्लैन् माध्यमे पाठयितुं तत् प्रतिदिनं पिता तत् दृष्ट्वा ओ एवं भवति वा बालकेन्द्रम् इति पूर्वं सः तु बहु पीडयन् अस्ति बालकेन्द्रं मास्तु संस्कृतं मास्तु एतेन कः लाभः अस्ति तेषां केरियर् एव सर्वं भवति नष्टं करोति इति मातरं निन्दयन् आसीत् बहु कोलाहलम् आसीत् गृहे इदानीम् एतत् सर्वं दृष्ट्वा एकस्मिन् दिने पिता दूरवाणीं कृतवान् कृत्वा एवम् उक्तवान् मान्ये माम् अहं तु इदानीं क्षमापणं याचयितुम् अहं दूरवाणीं कृतवान् मया बहु दोषः जातः इति सः बहु विषन्नः सः उक्तवान् अहं तु आश्चर्येण श्रुतवती ओ बहु एवम् अपि प्रभावः अस्ति वा इति सः इदानीं प्रतिदिनं गृहे गृहजनैः सह संस्कृते भाषणं करोति पश्यन्तु यः विरुद्धं करोति पूर्वं यः विरोधः अस्ति सः इदानीं संस्कृत अभिमानिः अस्ति सः इदानीम् अत्र बालकेन्द्रे बालरामायणं पाठयन्ती अस्मि अहं सः प्रतिदिन अभ्यासं कारयति गृहे बालानां कृते प्रतिदिनं अभ्यासं कारयन् अस्ति सः अतः आन्लैन् माध्यमे यदा वयं बालकेन्द्रं चालयामः तस्य प्रभावः गृहे अपि दृश्यते संस्कृतगृहं भवितुं शतप्रतिशतम् अवकाशः अस्ति इदानीम् अत्र शिक्षकाः अपि सर्वे वदन्ति मान्ये नो चेत् भगिनी इत्येव वयम् अत्र अधिकतया भगिनी इति वदामः भगिनी अहं यदा अत्र आन्लैन् माध्यमे पाठयन्ती अस्मि नो चेत् पाठयन् अस्मि तदा गृहे स्थितजनाः अपि तेन सह वदन्तः सन्ति इदानीं गच्छति आगच्छति उपविशति उत्तिष्ठति क्रीडति पिबति खादति इति वयं वदामः किल तत्सर्वं मम कृते श्रूयते तत्र गृहजनाः अपि वदन्तः सन्ति मम कृते पुनः मेसेजेस् सन्देशान् प्रेषयन्तः सन्ति एतत् शुद्धं वा अशुद्धं वा इति अतः आन्लैन् माध्यमे इदानीं वयं पाठयन्तः स्मः भवन्तः इदानीं प्रारम्भं कुर्वन्ति अतः भवन्तः चिन्तयन्तु केवलं भवन्तः बालकेन्द्रम् एव न चालयन्ति संस्कृतगृहनिर्माणमपि कुर्वन्तः सन्ति इदानीं प्रायशः पञ्चदश आरभ्य इत्युक्ते आगस्ट् 15 तः प्रारम्भः भविष्यति प्रायशः जुलै पञ्चदश क्षम्यतां जुलै पञ्चदशतः प्रारम्भः भविष्यति अतः तदारभ्य भवन्तः केवलं बालकेन्द्रमेव नास्ति संस्कृतगृहनिर्माणम् अपि कुर्वन्तः सन्ति कुर्वन्ति भवन्तः अतः कार्यद्वयं कुर्वन्ति इदानीं गृहनिर्माणं बालकेन्द्रचालनम् अतः वयं किं वदामः ओक बाणानिकि रेण्डु पिटल् अण्डर् चूसरा एवम् अस्ति अतः वयम् आनन्देन एतत् बालकेन्द्रं चालयामः संस्कृतगृहनिर्माणं कुर्मः अन्यदेकं वीडियो अस्ति अत्र बालकेन्द्रं चलन्ति गच्छन्ति तत्र अमेरिकादेशे परन्तु सः बालकः गृहम् आगत्य संस्कृते भाषणं करोति तस्य गृहं संस्कृतगृहम् अस्ति तदपि वीडियो अहं दर्शयामि केवलं वीडियोस् अहं किमर्थं दर्शयामि इत्युक्ते भवन्तः जानीयुः कथम् अस्ति एतस्य प्रभावः इति एव Okay.
क्रीडितुं जलाशयं गन्तुम् इच्छामि। इदानीं बहिः करोना अस्ति खलु, जलाशयं गन्तुं सम्यक् न, इदानीं मास्तु। पिस्तजा खादितुम् इच्छामि, आनाय इति वा? पुत्र, उक्तवती खलु, बहिः परिस्थितिः सम्यक् नास्ति इति, इदानीं पिस्तजा मास्तु। तत् मास्तु, एतत् मास्तु, किमपि मास्तु, किं करोमि अहम्? मम मस्तिष्कं खादसि खलु, पर्याप्तं न किम्? तत् स्वादिष्टं नास्ति, तदर्थमेव पिष्टजा इच्छामि। अत्र तत्र अत्र
यत्र अस्ति तत्र नास्ति अतः बालकेन्द्र द्वारा संस्कृत गृह निर्माणं कथं करणीयं इदानीं भवन्तः ज्ञातवन्तः भवन्तः इदानीं स्वी अनुभव द्वारा भवन्तः अग्रे गन्तुं नो चेत् अनन्तरम् अस्माकं कृते वक्तुम् अपि शक्नुवन्ति अस्तु इदानीं सन्देहाः सन्ति अन्तिमदशनिमेषाः सन्ति समयः बालकेन्द्रविषये कथम् इति केपि सन्देहाः सन्ति एकक्षणं वयं अन्म्यूट् कुर्मः इत्युक्ते कष्टं किमपि संशयः अस्ति चेत् तत्र चाट् बाक्स् मध्ये कृपया प्रेषयतु अस्तु कोऽपि प्रश्नः कृपया कोऽपि सन्देहः अस्ति चेत् प्रष्टुं शक्नुवन्ति संस्कृते वा हिन्दीभाषायां वा तेलुगुभाषायां वा आङ्ग्लभाषायां वा कथं वा भवतु समीचीनं मीन्स् गुड् यः कोऽपि प्रष्टुम् इच्छति स्वयम् अन्म्यूट् करोतु अनुमतिः दत्ता केवलं प्रश्नः निर्वहणविषये बालकेन्द्रनिर्वहणविषये कृपया अहमपि भाग्यनगरीया एव अतः भगिनी रामान्तपुर तः अस्ति अस्ति भवति अस्तु प्रश्नान् पृच्छन्तु शोभा भगिनी पञ्चदशदिनाङ्कतः शिबिराणि चालनीयानि इति भवन्तः वयं सर्वे जानीमः खलु समूहे वयम् उक्तवन्तः इदानीम् अद्य दिनाङ्कः अस्ति नवमदिनाङ्कः षड्दिनानि सन्ति षष्ठदिने बालकेन्द्रस्य आरम्भः भवेत् तर्हि तस्मात् पूर्वं का सिद्धता आवश्यकी एतत् एवं किमपि प्रश्नान् पृच्छन्तु One question from Sridevi Nair. I am from Mumbai. I can teach through medium of Hindi and English. Hope there will be students to learn through these mediums. Madhyamam tu kevalam prakeva.
you'll teach through English or any other language only in the initial stage, but not further. Okay. Another question from Sunita Rao. How to organize this Balakendram? Actually, the Telangana Samskrita Bharati, they have sent a site for everyone. Through that, they are registering, children are registering. So, you will be allotted some 20 students. You will teach for those 20 students. That we will do that, Chinta Nasti. Geetam's in WhatsApp group. Sure, those links will be shared with you. चिंता न कुर्वन्तु वयं संस्कृत भारती कार्यकर्ता वयं सर्वे एक कुटुंबी जनाः सर्वे मिलित्वा कार्यं कुर्मः न कापि चिंता. Will you provide us the required material or should we make our own? By Sri Chandana. No, संस्कृत भारती is behind you, that will provide you everything, every material and also will guide you every time also. Arjun sir, is there any WhatsApp group? Yes sir, already we are maintaining one WhatsApp group. Balakendram teachers group is maintaining. There you can add. How do we get material? We will meet after this training session. We will meet again and again. Punaha punaha milama. Chinta nasti. Okay. Ma'am, Satyam. Telangana Prantasya. संस्कृत गृह निर्माण विषय टुडेस टॉपिक भगिनी संस्कृत गृह निर्माण बालकेंद्रानाम द्वारा हाउ इट इज पॉसिबल भगिनी शोड नो सो तस्य विषये केपि संदेहः सन्ति संस्कृत गृहं मम गृहं संस्कृत गृहं स्वगृहं प्रथमं किं करणीयं के उपायाः पृच्छन्तु पुनः भगिनी बालकेंद्र स्वरूपमिति श्वः आगमिष्यति तदा इतोपि किञ्चित् पूर्वसिद्धतां कृत्वा आगच्छन्तु इदानीं संस्कृतगृह निर्माण विषये प्रश्नद्वयं प्रश्नत्रयं भगिनि विल देयर बी एनी सिलेबस फॉर द ग्रुप्स नो सिलेबस विल बी द सेम फॉर द थ्री ग्रुप्स ग्रुप्स मीन्स 1 टू 3 क्लासेस फर्स्ट ग्रुप एंड 3 4 5 classes will be the 4 5 6 classes will be the second group and 7th and 8th class are for the third group and we will teach the same syllabus for everyone. Can you see this? Yes ma'am. Ma'am, according to this we'll go further. Okay. Next to students who come to Balakendram didn't know Sanskrit, how can we teach them Sanskrit along with the help of Telugu language? Any time duration for Balakendram? Yes, 1 hour duration will be 1 hour and the medium of instruction will be only either Hindi or English or Telugu, any other language, only for a few days, not for a long time. Only in the initial stage we will teach in the other medium. As we are saying Samskrita Bharati, so Samskritam we are teaching. In the initial stage we have to teach the every particular word. For adults, for elders we won't teach in other medium. As they are small children, we are taking the help of another medium. Next 1 hour day for how many days? It means it's that Samskrita Bharati will definitely tell you afterwards. The time schedule will be given for you. Classes start in which app? Okay, platform. Okay. Oh, that's your wish. According to your convenience. Here, our shikshakas, teachers, they are using according to their convenience. Some are using Google Meet. Some are using, WebEx. And something other. Pre-conference calls. So, according to your convenience, you can use any other
धन्यवादः अस्तु वन मोर लास्ट क्वेश्चन people deciding nearby places can coordinate and so undo initial Sitaram but, but the thing is they have to register in Sanskrit Bharati a site will be given for everyone that will you have to forward that site that link Sivaram Krishna you have to forward that link and they have to register each and every student have to register in Sanskrit Bharati okay last question antima prashna we have will children get any certificate after study in complete certificate for children no no madam this is not certificate oriented course and this is a spoken Sanskrit spoken Sanskrit classes these are as we see outside no certificate will be given for any Telugu or Hindi spoken classes we have certificate for Sarala Sugama and for elders Pravesa Parichaya but this is only to learn Sanskrit through rhymes and songs and play but not certificate oriented after learning some slokas and songs balakendram Sanskrita Bharati balakendram will conduct competitions for them ikapi kimapi astiva prashnam अंतिम एक क्षण अस्ति अवश्यं सर्वेपि कृपया अहम् एकम् अंतिम वाक्यं वदामि दैट स्केड्यूल विल बी गिवन बाय संस्कृत भारती तेलंगाना हाउ मेनी डेज एंड हाउ मच टाइम एवरीथिंग विल बी गिवन बाय द तेलंगाना संस्कृत भारती सो अतः अहं किं वक्तुम् इच्छामि संस्कृत बालकेन्द्र द्वारा कृपया गृहनिर्माणम् अपि कुर्वन्तु तस्य अपि इदानीं बहु अवकाशः अस्ति आवश्यकता यदा अस्ति तदा अवकाशः अपि अस्ति अतः तस्य अवकाशं वयम् इदानीं उपयोगं कर्तुं प्रयत्नं कुर्मः धन्यवादाः नमस्कारः धन्यवादाः भगिनी भवत्याः अमूल्यं समयं दत्त्वा अस्माकं प्रशिक्षणवर्गम् आगत्य बालके संस्कृतगृहनिर्माणविषये स्वानुभवं कारणं संस्कृतकुटुम्बः स्वानुभवं कानिचन उदाहरणानि दर्शितवती धन्यवादाः अस्माकं संस्कृतभारती तेलंगाणा पक्षतः अस्तु धन्यवादाः पत्राणि पद्मावती माता सूचनाः वदति वा अस्तु सर्वेभ्यः नमस्कारः प्रथमम् अहम् अरुणा भगिन्यै नमस्कारः पुनः पुनः वदामि किमर्थम् इत्युक्ते अमूल्यसमयं स्वीकृत्य भवती अत्र आगत्य विशेषसूचनाः मुख्यतः किमिति केवलं बालकेन्द्रचालनं माध्यमेन संस्कृतगृहाणां निर्माणं भवितुम् अर्हति इति सर्वेषां सूचनारूपेण दत्तवती उदाहरणरूपेण अपि दत्तवती भवत्यै अहं भूरि भूरि नमांसि सूचना लिंक अस्माकं ग्रुप मध्ये स्थापितं बालानां पंजीकरणाय बालकेन्द्र आरम्भः पञ्चदश दिनांकतः षड् दिनानि सन्ति प्रचारः करणीयः अहं प्रार्थितवान् समूहे अपि कृपया स्वस्व मित्र ग्रुप्स मध्ये स्थापयन्तु बालेभ्यः शिक्षणं दीयते अतः ये पञ्जीकृताः तेषामेव अवकाशः भविष्यति అందరికి ముఖ్య సూచన మీ దగ్గర మీకు పంపించినటువంటి లింక్ లో లింక్ ను మీ యొక్క వాట్సాప్ గ్రూప్ ద్వారా గానీ ఇంకా మరి ఫేస్బుక్ మాధ్యమైన గానీ మీరు అందరికీ తెలియపరచాలంటే
పిల్లలు రావటానికి అవకాశం ఉంటుంది ఎక్కువ మంది పిల్లలు. ఎందుకంటే పిల్లలే మనకు నేర్చుకోవటానికి, మనం సంస్కృతం నేర్చుకోవటానికి అవకాశం. కాబట్టి మనం పిల్లలకు నేర్పుతున్నామని అనుకుంటున్నాం, కానీ వాళ్ళకు నేర్చిపోయే అవకాశం మనకు వాళ్ళు ఇస్తున్నారు. అందువల్ల మీరు తప్పకుండా ఈ అవకాశాన్ని ఉపయోగించుకోవాలి. అందువల్ల తప్పకుండా ఉపయోగించుకోండి. ధన్యవాదయ్య. పునః శ్వః సాయం 3 వాదనే 5 నిమిషపురం 10 నిమిషపురమే ఆగచ్చామః. శాంతి మంత్ర స్వాతి భగిని, శాంతి మంత్రం. సర్వే భవంతు సుఖినః, సర్వే సంతు నిరామయాః, సర్వే భద్రాణి పశ్యంతు, మా కశ్చిత్ దుఃఖ భాగ్ భవేత్. ఓం శాంతి శాంతి శాంతి.